अथ क्रियानिष्पत्तिस्थलम् परकाये क्रियापत्तिः वरकाये क्रियापत्तिः कल्पितैव प्रकाशते कल्पितैव प्रकाशते रज्जौ भुजङ्गवद्यस्मात् रज्जौ भुजङ्गवद्यस्मात् क्रिया निष्पत्तिमानयम् क्रिया निष्पत्तिमानयम् नि नाम््यानि कर्माणि नानि नानिम्यानि कर्माणि तानि नो जन्म हेतवः तानि नो जन्महेतवः अग्निदग्धानि बीजानि ग्निदग्धानि बीजानि यथा नाङ्कुरकारणम् यथा नाङ्कुरकारणम् कर्मणा किम् कृतेनापि कर्मणा किम् कृतेनापि नानिनो निरहङ्कृतेः नानिनो हङ्कृतेः विक्रिया प्रतिबिम्बस्था विक्रिया प्रतिबिम्बस्था किम् करोति मद्युतेः किं करोति हि मद्युतेः चन्द्रस्य मेघ चन्द्रस्य मेघ यथा गमन कल्पना।, कल्पना तथा देहस्थ स्य सम्बन्धात् तथा देहस्य सम्बन्धात् आरोप्या स्यात् क्रियात्मनः आरोप्या स्यात् क्रियात्मनः नानि कर्म निरूढोऽपि नानि कर्म निरूढोऽपि लिप्यतेन क्रिया फलैः लिप्यतेन क्रियाफलैः घृतादिना यथा जिह्वा घृतादिना यथा जिह्वा भोक्त्री चापि न लिप्यते भोक्त्री चापि न लिप्यते निरस्तो बाधिसम्बन्धे निरस्तोपाधिसम्बन्ध जीवेया या क्रिया स्थितिः सा सा प्रतीतिमात्रेण सा सा प्रतीतिमात्रेण निष्फला चात्र लीयते निष्फला चात्र लीयते गच्छन् तिष्ठन् स्वपन्वापि गच्छन् तिष्ठन् स्वपन्वापि न निष्कर्मास्ति कश्चन न निष्कर्मास्ति कश्चन स्वभावो देहिनां कर्मा स्वभावो देहिनां कर्म नानिनां तत्तु निष्फलम् नानिनां तत्तु निष्फलम् परिपूर्णमहानन् परिपूर्ण महानन्दा भाविनः शुद्ध चेतसः भाविनः शुद्ध चेतसः न भवेत्कर्म कार्पण्यम् न भवेत्कर्म कार्पण्यम् नानाभोगलप्रदम् नानाभोगफलप्रदम् क्रियानिष्पत्तिस्थलम्